ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्यं तथा दाहे स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पा पर्वतयेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। इति नागस्तोत्रं सम्पूर्णम्। ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्यं तथा दाहे स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पा पर्वतयेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। इति नागस्तोत्रं सम्पूर्णम्। ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्यं तथा दाहे स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पा पर्वतयेषु
धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। इति नागस्तोत्रं सम्पूर्णम्। ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीतः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। खाण्डवस्यं तथा दाहे स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। ये सर्पा पर्वतयेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। इति नागस्तोत्रं सम्पूर्णम्। ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीतः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। खाण्डवस्यं तथा दाहे स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। ये सर्पा पर्वतयेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। इति नागस्तोत्रं सम्पूर्णम्। ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीतः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा। खाण्डवस्यं तथा दाहे
स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा ये सर्पा पर्वतयेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा इति नागस्तोत्रं सम्पूर्णम्। ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा विष्णुलोके च ये सर्पा वासुकी प्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा रुद्रलोके च ये सर्पा तक्षका प्रमुखास्तथा नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा खाण्डवस्यं तथा दाहे स्वर्गे च ये समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा सर्पः सत्रे च ये सर्पा अस्थिकेनाभिरक्षिता नमोऽस्तुभ्यं तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा प्रलये चैव ये सर्पा कार्कोटप्रमुखश्च ये नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा धर्मलोके च ये सर्पा वैतरण्या समाश्रिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा ये सर्पा पर्वतयेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा ग्रामे वा यादिवारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा पृथिव्यां चैव ये सर्पा बीलसंस्थिता नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यं सुप्रीता प्रसन्ना सन्तु मे सदा इति नागस्तोत्रं सम्पूर्णम्।